శ్రీ గురుభ్యో నమః. హరి ఓం. ఓం గణానాం త్వా గణపతిగుం హవామహే కవిం కవీనాం ఉపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పతానః శృण्वन्नोतिभिः सेदसादनम् प्रणो देवी सरस्वती वाचेभिर्वाचिनीवती दीनामवित्रयवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम् ॐ भ्रातरग्निं भ्रातरिन्द्रं हवामहे भ्रातर्मित्रावरुणः भ्रातरश्विनः भ्रातरतिथं भूषणं ब्रह्मणस्पतिं भ्रातः सोममुतरुद्रगं हुभेमां भ्रातर्जितभगभुग्रगं हुभेमां वयं पुत्रमदिथेर्ह्यो विदर्था आर्द्रश्चिद्ध्यं मन्यमानस्तुरच्चित् राजा छिद्ध्यं भगं भक्षीभ्यः भगप्रणेधर्भगः सत्यराजः भगेमान् धियमुतवदतन्नः भगप्रणो जनयगोभिरश्वैः भगप्ररभर्रभन्तः स्यामः उतेदानीं भगवन्तः स्यामः उदप्रविद्धोदमध्येऽन्नः उदोदिता भगवन् सूर्यश्च वयं देवानागं सुमतोष्यामः भग एव भगवागुमस्तु देवाः तेन भयं भगवन्तः स्यामः त्वं त्वावगः सर्वहित्यो हवीमि क्षणो भगपुरये ताववेह समद्भरायोषसो नमन्था दधिघ्रावे पशुचये पदाय अर्वाचीर्हं वसुभिधं वहन्नः रसमिवाश्वाभाजिनः वहन्तु अश्वावतेर्गौमतेर्नौशासः वीरवतेर्सदमुच्चन्तु भद्राः धृतं दुहानागं विश्वतब्रवीणाः योऽहं पादस्वस्तिभिः सदा नः होमाग्नेर्भागिरगं सन्तमता भागं शुगीर्षते अभागमग्ने तं कुरु मामग्नेर्भागिनं कुरु योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवते चन्द्रमा वा अभां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवते एवं वेदा योपामायतनं वेदा आयतनवान् भवते अग्निर्वापामायतनम् आयतनवान् भवते योऽग्निरायतनं वेद आयतनवान् भवते आपो वाग्निरायतनम् आयतनवान् भवते एवं वेद योपामायतनं वेद आयतनवान् भवते ॐ वायुर्वापामायतनम् आयतनवान् भवते यो वायोरायतनं वेद आयतनवान् भवते आपो वै वायोरायतनम् आयतनवान् भवते एवं वेद योपामायतनं वेद आयतनवान् भवते असौ वै तपन्नपामायतनम् आयतनवान् भवते यो मुष्यतपदायतनं वेद आयतनवान् भवते आपो वा अमुष्यतपदायतनम् आयतनवान् भवते एवं वेद योपामायतनं वेद आयतनवान् भवते चन्द्रमा वापामायतनम् आयतनवान् भवते यश्चन्द्रमसायतनं वेद आयतनवान् भवते आपो वै चन्द्रमसायतनम् आयतनवान् भवते एवं वेद योपामायतनं वेद आयतनवान् भवते नक्षत्राणि वापामायतनम् आयतनवान् भवते यो नक्षत्राणामायतनं वेद आयतनवान् भवते आपो वै नक्षत्राणामायतनम्
आयतनवान् भवति एवं भेदा योपामायतनं वेदा आयतनवान् भवति पर्जन्यो वापामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति एवं भेदा योपामायतनं वेद आयतनवान् भवति संवत्सरो वापामायतनम् आयतनवान् भवति यत्संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति एवं भेदा यो सुनाभं प्रतिष्ठितां वेद प्रत्येव तिष्ठते राजाधिराजाय प्रसीदायिने नमो वयं वै श्रवणाय कुर्महे तमे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ शान्ति शान्ति शान्तिः श्रीगुरुभ्यो नमः हरिः ओम् न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानशुः परेण नाकं निहितं गुहायां बिभ्राजते तद्यतयो विशन्ति वेदान्तविज्ञानसुनिश्चितार्थः सन्न्यासयोगात् यतयः शुद्धसत्त्वाः ते ब्रह्मलोके दुभरान्तकाले परामृतात् परिमुच्यन्ते सर्वे दह्रं विभावं परमेश्वभूतं यत्पुण्डरीकं पुरमध्यसगस्तम् तत्रापि दग्रं गगनं विशोकस्तस्मिन् यदन्तस्तदुपासितव्यम् यो वेदादौ स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः ॐ शान्तिः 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 श्रीगुरुभ्यो नमः हरिः ओम् भजो रे भजो रे गणनाथं भजो रे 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 बुद्धिप्रदायक पापविनाशक बुद्धिप्रदायक पापविनाशक विघ्नेशं भजो रे विघ्नेशं भजो रे विघ्नेशं भजो रे अभयप्रदायक आनन्ददायक अभयप्रदायक आनन्ददायक
गणनाथं भजो रे शिवनन्दनं भजो रे गणनाथं भजो रे शिवनन्दनं भजो रे गणनाथं भजो रे गणनाथं भजो रे गणनाथं भजो रे बुद्धिप्रदायक पापविनाशक बुद्धिप्रदायक पापविनाशक विघ्नेशं भजो रे विघ्नेशं भजो रे अभयप्रदायक आनन्ददायक अभयप्रदायक आनन्ददायक शिवानन्दनं भज रे गणनाथं भजो रे शिवानन्दनं भजो रे गणनाथं भजो रे शिवानन्दनं भजो रे गणनाथं भजो रे शिवानन्दनं भजो रे गणनाथं भजो रे गणनाथं भजो रे
जय साई माँ मंगल करनी माँ साई संकट हरनी लोकपालिनी माँ साई त्रिशूलधारिणी मातृलोकपालिनी माँ साई त्रिशूलधारिणी जय जय साई माँ शिव शंकर शंभो भोलेनाथ शंभो हर साईनाथ शंभो हर भोलेनाथ शंभो हर साईनाथ शंभो शिव शंकर शंभो सद्गुरु साई सरस्वती Krishna
हरि माता पिता दीन बंधु सखा हरि माता पिता दीन बंधु सखा मेरे चरणों में साई मेरा कोटि प्रणाम हरि माता पिता दीन बंधु सखा मेरे चरणों में साई मेरा कोटि प्रणाम साक्षी दो मेरे साई शिवा मुझे साक्षी दो मेरे साई शिवा मुझे मुक्ति दो मेरे साई शिवा हमें मुक्ति दो मेरे साई शिवा हरि माता पिता दीन बंधु सखा मेरे चरणों में साई मेरा कोटि प्रणाम हरि माता पिता दीन बंधु सखा मेरे चरणों में साई मेरा कोटि प्रणाम मुझे शक्ति दो मेरे साई शिवा मुझे भक्ति दो मेरे साई शिवा मुझे मुक्ति दो मेरे साई शिवा मुझे मुक्ति दो मेरे साई शिवा हरि माता पिता दीन बंधु सखा तेरे चरणों में साई मेरा कोटि प्रणाम नारायण गोविंद माधव हरि नारायण गोविंद केशवा सत्यनारायण गोविंद माधव हरि नारायण गोविंद केशवा सत्यनारायण गोविंद माधव हरि नारायण गोविंद केशवा नारायण गोविंद माधव हरि नारायण गोविंद केशवा हरे कृष्णा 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 हरे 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 राम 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 हरे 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 राम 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 हरे नारायण गोविंद माधव हरि नारायण गोविंद केशवा हरे कृष्णा
समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु ॐ शान्ति शान्ति जय बोलो भगवान श्री सत्य साई बाबा जी